व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागदेशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अपृक्त एकाल प्रत्ययः इति सूत्रस्य व्याख्यानं भाष्यदृष्ट्या वर्तते। तत्र न वचन सामर्थ्यात् न भविष्यति इत्यस्य व्याख्यानम् इति यावत् व्याख्यानं जातम् आसीत्। यतो हि अत्र अण्योर्लुगर्थमिति चेरणेति प्रसंगः एवमेव भाष्यकारेण अत्र न विषयेपि तत्र अतिव्याप्तिः कृता। तस्य वारणार्थं भाष्यकारेण समाधानं दत्तं न वचन सामर्थ्यात् न भविष्यति, अर्थात न इत्यस्य विधानं यत् जातं चेत् तस्य लुगेव स्यात् तर्हि ण विधानमेव व्यर्थं स्यात् इति कृत्वा अत्र णवचन सामर्थ्यात् एतस्य लुक् न भवति एवं रूपेण समाधानं दत्तमासीत्। भाष्यकारः एतत् विषये वदति अत्र णवचनस्य अनर्थकता एव नास्ति, तस्य सार्थकता पूर्वेव सिद्ध्यति। अतः तद्दृष्ट्या एतत् न वक्तुं शक्यते यत् णवचन सामर्थ्यात् तस्य लोपः न भविष्यति। कथं तस्य चरितार्थता वर्तते? भाष्यकारः वदति, पूर्वं वार्तिकं वर्तते, वचन प्रामाण्यति चेत् फङ् निवृत्त्यर्थं वचनं, वचन सामर्थ्यादि चेत् तन्न फङ् निवृत्त्यर्थम् एतस्यात् फगतो मा भूति। वस्तुतः यत्र यय प्रत्ययस्य प्राप्तिः भवति तत्र ययोश्च इति सूत्रेण अत्र तयोः प्रबाध्य फक् प्रत्ययस्य विधानं भवति। तो तत्र फक् प्रत्ययः न भवेत्, ण प्रत्ययः भवेत्। एतदर्थम् अत्र ण वचनं सार्थकं भवति। यदा ण वचनं भवति तर्हि तस्य चरितार्थता तु ययोश्च इति सूत्रेण प्राप्तस्य फकः बाधनार्थं भवत्येव। णवचनस्य सार्थकता संजाता, अनन्तरं तस्य लुक् भवेदेव। लुक् णवचन सामर्थ्यात् तस्य लुक् संबाधनं यत् कथनं वर्तते तत् समीचीनं नास्ति। वार्तिककारः अग्रे वक्ति तस्मिन् विषये, पैलादिषु वचनासिद्धं यद्येतावत् प्रयोजनं स्यात् पैलादिष्वेव अस्य पाठं कुर्वेत् तत्र पाठात् अन्येषामपि फकः निवृत्तिर्भवति। एवं सिद्धे सति यद् अयं णं शास्त्रज्ञाप्यति आचार्यः न स लुक् भवति। तात्पर्यं किं भवति एतस्य? केवलं ण विधानस्य फगः बाधनम् एव प्रयोजनं चेत् तन्न इति तात्पर्यं। यद्येतावत् प्रयोजनं स्यात्। कथं? पैलादिषु एव अस्य पाठं कुर्वेत्। एतस्य
तत्र पैलादिषु एव पाठः स्यात्। पैलादिषु पाठसामर्थ्यात् अत्र यत् सूत्रं भवति पैलादिभ्यश्च, पैलादिभ्यश्च इति सूत्रस्य तात्पर्यं भवति कथयामि तावत् एभ्यः युव प्रत्ययस्य लुक् स्यात्। अर्थात पैलादिगण पठिताः ये शब्दाः सन्ति तेभ्यः विहितः यः युव प्रत्ययः तस्य लुक् भवति। ययोश्च इति सूत्रेण यत् फकः विधानं भवति तत्र तस्य अर्थः भवति गोत्रे यौ ययौ तदन्तात् फक् स्यात्। अत्र गोत्रे यदा यय प्रत्ययस्य इय प्रत्ययस्य विधानं भवति तदा फक् प्रत्ययस्य प्राप्तिः युवापत्ये एव स्यात्। तेन तस्य फकः निवृत्तिः अत्र पैलादिभ्यश्च इति सूत्रेण स्वयमेव स्यात्। तस्य तथा पाठ्यस्वीकरणात् फलतः णबाधनार्थं फकः बाधनार्थं ण प्रत्ययस्य यद् सामर्थ्यं कल्पते तत् समीचीनं नास्ति इत्यर्थः। तत्र पाठात् अन्येषामपि फकः निवृत्तिर्भवति चेत् तत्र पाठ सामर्थ्यात् तथा उच्यते तदा अन्येषामपि फकः निवृत्तिर्स्यात्। तो एवं सिद्धे सति यद अयम णं प्रत्ययम शास्ति पृथक्तया ण प्रत्ययस्य विधानं विदधाति सूत्रकारः तेन ज्ञाप्यते यत् आचार्यः ज्ञापयति यत् अस्य लुग् न भवति। अर्थात णो विधानं फगबाधनार्थम अचरितार्थम वर्तते। फलतः अत्र ण विधानस्य अचारितार्थत्वात् णवचन सामर्थ्यादेव तस्य लुक् न भवति। अतः तत्र दोषः नास्ति। एवं अत्र विचारः भवति अलग्रहणे यद् भवतः कथितं यद् लाघवं भवति तदपि समीचीनं नास्ति। तानि एतानि त्रीणि ग्रहणानि भवन्ति। अलग्रहणेपि अपृक्त एकाल प्रत्यय इत्यत्र अलग्रहणेपि एतेषां त्रयाणामपि ग्रहणम् आवश्यकं भवति। अपृक्त संज्ञायां हल ग्रहणं कर्तव्यम्। अपृक्त संज्ञायां हल ग्रहणं तु कर्तव्यमेव भवति। अपृक्तं हल लुप्यते। अत्र तत्र अपृक्त एकाल प्रत्ययः अत्र अपृक्त एक हल प्रत्यय एवं रूपेण करणीयं भवति। यतो हि सर्वत्र हलः अपृक्तस्य अपृक्त संज्ञकस्य हलः एव लोपः भवति, न कुत्रापि अचः लोपः भवति। फलतः अत्र हल ग्रहणेव करणीयम्, अलग्रहणं न करणीयम्। स्वादिलोपे हलः ग्रहणं न कर्तव्यम्, अन्यथा किं स्यात्? तत्र स्वादिलोपे अर्थात् हलङ्ग्याभ्यो दीर्घात् सूतिस्य पृक्तं हल इत्यत्र यद् द्वितीय हल ग्रहणं न कर्तव्यम् इत्यर्थः। यतो हि यदा अपृक्त संज्ञा हलः एव भवति तर्हि अपृक्त इत्यनेन हलः ग्रहणं स्वयमेव स्यात्। फलतः तत्र हलङ्ग्याभ्यो दीर्घात् सूतिस्य पृक्तं हल इति सूत्रे हल ग्रहणस्य आवश्यकता न भवति। तो अत्र एवं तत्र अणयोर् लुक् ग्रहणं कर्तव्यम्। यत्र अण् प्रत्ययस्य इय प्रत्ययस्य लुक् भवति तस्मिन् विषये तत्र ग्रहणं कर्तव्यं भवति।
एवं एतेषां तत्र अलग्रहणे तत्र यल्लाघव प्रदर्शितं भवता तल्लाघवम् अत्र नास्ति। कथम्? अलग्रहणेऽपि वै क्रियमाणे तान्येव त्रीणि ग्रहणानि भवन्ति। अपृक्तसंज्ञाम् अलग्रहणं कर्तव्यं, स्वादिलोपे हलाग्रहणं कर्तव्यम्, अणियोर् लुक् ग्रहणं न कर्तव्यं भवति। अपृक्तग्रहणं कर्तव्यं भवति। अतः अत्र न कश्चन लाघवः। ये लाघव विषये चिन्तनं भवतः दत्तं तल्लाघवम् अत्र नास्ति। भाष्यकारः वदति अलग्रहणे लाघवमस्ति। किमस्ति लाघवम्? अयमस्ति विशेषः अलग्रहणे क्रियमाणे एकग्रहणं न करिष्यते। अलग्रहणं यदा क्रियते अपृक्त एकाल प्रत्ययः तत्र एक शब्दस्य ग्रहणस्य आवश्यकता नास्ति। यत्र अल् तु सर्वत्र एकमेव भवति। अल् इत्यस्य नाम किम्? अल् प्रत्याहार घटित वर्णः। तो अल् अल्त्वं प्रत्येकं जायते, प्रत्येकं परिसमाप्ति भवति। तो प्रत्येकं वर्णे अल्त्वं विद्यते। अतः सर्वत्र अल् एक एव भवति। फलतः अत्र एक ग्रहणस्य आवश्यकता न भवति। तत्र प्रश्नः भवति कस्मान् न भवति दर्विः जाग्रीभिः। अत्र द्रिधातोः अत्र व्रीदृभ्यां विन् इति औणादिक सूत्रात् अत्र विन् प्रत्ययः भवति। एवं जाग्रीभिः तत्र जागृनिद्रा क्षयो धातोः अत्र ज्री ग्री इत्यादि सूत्रेण यदपि सूत्रम् औणादिकं सूत्रं तेन किन् प्रत्ययः भवति। अत्र किन् प्रत्यये विन् प्रत्यये तत्र वि घटकस्य इकारस्य क्युन् इत्यत्रापि विन् इत्येव अवशिष्यते। वि इति तद्घटकः यः इकारः सः अनुनासिकः नास्ति। अनुनासिकत्वाभावात् तत्र उपदेशे नासिक इति सूत्रेण तत्र वि घटकस्य इकारस्य विन् इति इत्यत्र वि घटकस्य इकारस्य विन् इत्यत्र वि घटकस्य इकारस्य च लोपः भवति। फलतः अत्र अनुबन्धलोपे स्वादिकार्ये सति दर्भिः जाग्रीभिः इति निष्पद्यते। अत्र एतद् उदाहरणं कथं दत्तं? यतोहि अत्रापि नकारः यः भवति विन् इत्यत्रापि क्विन् इत्यत्र नकारः। सः नकारः तत्र तस्य लोपः भवति चेत् अत्र एक ग्रहणं न क्रियते तर्हि एकाल इति शब्दस्य तत्र अल् इति प्रत्ययस्य विशेषणम् अत्र वर्तते। तेन किं स्यात्? अत्र वि इति यद् वर्तते उभयत्र तत्र वि इति समुदायस्यापि अपृक्त संज्ञा स्यात्। अतः एतस्यापि लोपः स्यात्। यतोहि अत्रापि अल् वर्तते। यद्यपि अल्त्वम् एकत्रैव भवति, अल्त्वं वर्णमात्रम्। अत्र वि इत्यत्र इकारः वकारः इति वर्णद्वयम्। तर्हि अत्र अल्त्वं कथं स्यात्? एतत् अयं विचारः भवितुम् अर्हति। भाष्यकारः अत्र वदति कस्मान् न भवति दार्भिः जाग्रीभिः इति विचारः भवति। कथम् अत्र केवलम् एक ग्रहणं विना अत्र अपृक्त संज्ञा स्यात् वि इत्यस्य? अत्र उच्यते
यतो हि अत्र इदमस्ति यत् अल्त्वम् उभयत्र वर्तते, इकारेपि वर्तते वकारेपि वर्तते। अतः अल्त्व जाति मत्वम् इति उभयत्र सत्वात् तस्य अल्पेन ग्रहणम् इति मत्वा अयं विचारः अत्र दत्तः वर्तते। अतएव भाष्यकारः तथा समददाति अलेव यः प्रत्ययः, अर्थात अलमात्रं यः प्रत्ययः भवतु। अत्र एवं नास्ति, अत्र वि इत्यत्र अवशिष्टः यः वि इति वर्तते तत्र प्रत्ययः स च प्रत्ययः अलमात्रवृत्तिर्नास्ति। अस्माद्धेतोः अत्र दोषः न भवति इति भाष्यकारः समददाति। अलेव यः प्रत्ययः, अत्र अलमात्र प्रत्ययः नास्ति, अत्र अलद्वयं वर्तते वि इत्यत्र, अतः अत्र दोषः नास्ति इति वदति भाष्यकारः। अत्र विचारः भवति भाष्यकारेण किं वक्तव्यमेतत्, अर्थात् एतादृशमेव व्याख्यानं करणीयं भवति। अलेव यः प्रत्यय इति अल् प्रत्ययः अल् इति एव रूपेण, अल् प्रत्यय एव रूपेण व्याख्यानं भवतु नाम उच्यते नहि। कथम अनुच्यमानं गंस्यते, यदा अल एव प्रत्ययः अल प्रत्ययः एवं रूपं व्याख्यानं तथा नाश्रियते अथवा तथा कथनं नास्ति चेत् तर्हि अयम् अर्थः अल् प्रत्ययः इत्यनेन कथम् आगच्छेत्। यदा एक ग्रहणं क्रियते, एकश्चासौ अल् इति एकाल्, एकाल् चासौ प्रत्ययः इति एकाल् प्रत्ययः एवं रूपेण तत्र एकाल् मात्र प्रत्ययः गृह्यते। यत्र केवल अल् इति गृह्यते, अलमात्र ग्रहणे अलेव यः प्रत्ययः इति इत्यस्य व्याख्यानं यदा अलेव प्रत्ययः एवं यदा उच्यते तदा भवितुमर्हति, अन्यथा कथं स्यात्। अतएव कथम् अनुच्यमानं गच्छते इति प्रश्नः भवति। भाष्यकारः कथयति चेत् तत्र अल् समुदायः विवक्षितः स्यात्, तत्र केवलम् अपृक्त प्रत्ययः इत्येव सूत्रं स्यात्, तत्र अल् ग्रहणं न कृतं भवेत्। अल् ग्रहणं तत्र वर्तते। अनेन ज्ञायते यत् अलेव यः प्रत्ययः अलमात्र प्रत्ययः स एव अत्र गृह्यते। यदि च यो अल् च अन्यश्च तत्र स्यात् अल् ग्रहणम् अनर्थकं स्यात् इति भाष्यकारः व्याख्याते। यदि च यः अल् च अन्यश्च, अलपि स्यात् किञ्चित् अन्योऽपि स्यात्। अत्र अन्यः इति कथनेन किं स्यात्, यतो हि यः कश्चन वर्णः स्यात् सोऽपि अलेव भवेत्। तर्हि यः अल् अन्यश्च तत्र स्यात् इति कथनस्य किं तात्पर्यम् इति कथनस्य तात्पर्यम् अल् व्यक्तिः प्रथमा अन्या काचन व्यक्तिः चेत् अलेव वर्तते, तत्र अल् द्वयम् अल्त्वं प्रत्येकं वर्णे परिसमाप्यते इति कृत्वा तदतिरिक्तः यः अन्यः वर्णः स अलमात्रत्वेन तस्य ग्रहणं न स्यात्, तत् अल् द्वयम् इति रूपेण तस्य ग्रहणं स्यात् इति कृत्वा यः अल् च अन्यश्च तत्र स्यात् इति कथनस्य तात्पर्यम् आगच्छति। अतः अल् ग्रहणम् अनर्थकं स्यात्। यतो हि अल् ग्रहणम् अत्र वर्तते, तेन अलेव यः प्रत्ययः तस्यैव ग्रहणं स्यात्, एक ग्रहणस्य आवश्यकता नास्ति इति समाहितं भगवता भाष्यकारेण। तदा उच्यते भवतः कथनं वर्तते अल् ग्रहणेन तत्र एक ग्रहणस्य आवश्यकता नास्ति इति कृत्वा तत्र लाघवं वर्तते।
अतएव अपृक्त एकाल प्रत्यय इत्यत्र अलग्रहणं कृतं वर्तते तदपि न समीचीनं। कथं समीचीनं नास्ति? हलग्रहणेऽपि वै क्रियमाणे एकग्रहणं न करिष्यते। अत्रापि सूत्रमित्थं स्यात् अपृक्त हल प्रत्यय इत्थं सूत्रं क्रियमाणेऽपि एकग्रहणस्य आवश्यकता नास्ति। हलेव यः प्रत्ययः इति हल प्रत्ययः इति तथा व्याख्यानं स्यात्। अलग्रहणस्य आवश्यकता एव नास्ति। कथं तत्र अत्र अलग्रहणं क्रियते? तदा उच्यते कस्मान्न भवति दर्भिः जाग्रविः इत्यत्र। अत्र कथं स्यात्? अत्र तु हलन्तत्वाभावात् तत्र प्राप्तिरेव नास्ति एतस्य सूत्रस्य। यतोहि अत्र साम्प्रतिकः विशब्दः वर्तते। क्युवादिषु भूतपूर्वगतिर्न लभ्यते तत्र अपृक्तसंज्ञायां हल ग्रहणेन हलवान् एव गृह्येते। यथा तत्र गुरोश्चल इत्यत्र हलवान् इत्यस्य ग्रहण गुरुवान् इत्यस्य ग्रहणं भवति। एवं अत्र वि इति साम्प्रतिकस्य ग्रहणं वर्तते। वैरप्रक्तस्य इत्यत्र वि तत्र भूतपूर्वस्य वि इत्यस्य ग्रहणं तत्र भवति। अतः अत्र कथं स्यात्? अत्र उच्यते हलेव यः प्रत्ययः हल प्रत्ययः। तत्रापि प्रश्नः भवति किम् एतादृशं तत्र सूत्रमेव पठनीयं भवेत् वा? किं वक्तव्यमेतत्? नहीं। कथम् अनुच्यमानं गृह्यते? यदा तत्र उच्चारणं न भवति सूत्रे तथा सूत्रस्वरूपं नाङ्गीक्रियते तर्हि कथम् एवं भूतम् एतस्य स्वरूपं स्यात् सूत्रस्य? उच्यते हलग्रहण सामर्थ्यात्। अत्र हलग्रहणं क्रियते। हलत्वमपि प्रत्येकं वर्णे भवति, प्रत्येकं व्यञ्जनवर्णे। यदि च यो हल च अन्यश्च तत्र स्यात् हलग्रहणम् अनर्थकं स्यात्। एवं भगवता भाष्यकारेण हलग्रहणस्य समर्थनं हलग्रहणस्य खण्डनं विदधाति अत्रोच्यते। अस्ति अन्यद् हलग्रहणस्य प्रयोजनं। किं? हलन्तस्य यथा स्यात् अजन्तस्य मा भूत्। अर्थात हलन्तस्यैव अपृक्त संज्ञा भवति, अजन्तस्य न भवति। एवं तर्हि सिद्धे सति यदल ग्रहणं क्रियमाणे एक ग्रहणं करोति तद् ज्ञाप्यति आचार्यः अन्यत्र वर्णग्रहणे जाति ग्रहणं भवति। अत्र तात्पर्यं वर्तते हल ग्रहणं भवतु वा अल ग्रहणं भवतु वा एक ग्रहणस्य प्रयोजनं किमस्ति? हल ग्रहणे तथा समाधानं भवितुमर्हति वा न वा भवितुमर्हति? एतद्विषये किञ्चित् भाष्यकारः सम्यक् चिन्तयति। स च प्रतिपादयति यत् यत्र कुत्रापि अलग्रहणं भवतु वा हलग्रहणं भवतु वा तत्र जातिग्रहणमपि इष्यते। जातिग्रहणात् अल्तोजात्यवच्छिन्नस्य हल्तोजात्यवच्छिन्नस्य ग्रहणात् तत्र अनेके हलवर्णाः अलवर्णाः वा तत्र गृहीताः स्युः। फलतः समुदायस्य अपृक्तसंज्ञा स्यात्, केवलम् एकस्य वर्णस्य अपृक्तसंज्ञा न स्यात्। एतदर्थम् अत्र एकग्रहणम् आवश्यकं वर्तते। एवं तर्हि सति यदल ग्रहण क्रियमाणे एक ग्रहणं करोति तद्याप्यति आचार्यः अन्यत्र वर्णग्रहणे जाति ग्रहणं भवति। अत्र प्रयोजनं किमस्ति? जाति ग्रहणस्य। किमेतस्य ज्ञापने प्रयोजनं? दम्भेर्हल ग्रहणस्य जातिवाचकत्वात् सिद्धम् इत्युक्तं तद् उपपन्नं भवति। दम्भेर्हल ग्रहणस्य दम्भेर् इत्यत्र यत् हल ग्रहणं वर्तते
तत्र दम्भे इत्यत्र हलग्रहण सामर्थ्यात् यतो हि एतत् वार्तिकं वर्तते। दम्भेर हलग्रहणः जातिवाचकत्वात् सिद्धम् इति तत्र वार्तिकं वर्तते। अर्थात् हलग्रहण विषये जाति जातेर ग्रहणं हल तो जाति छिन्नस्य ग्रहणं भवति इति तत्र उक्तं वर्तते। फलतः अलग्रहणेऽपि जातिग्रहणं स्यात्। तेन अत्र समुदायस्यापि अपृक्तसंज्ञा भवितुम् अर्हेत्। स न भवेत् केवलम् एकस्यैव स्यात्। अपृक्तसंज्ञा एकस्यैव वर्णस्य स्यात्, तत्रापि अलवर्णस्य स्यात्। एतदर्थम् अत्र एकग्रहणं, यतो हि यथा स्थितिः अलग्रहणे वर्तते तथैव हलग्रहणे वर्तते। न च अत्र हलग्रहणे तत्र लाघवं, न च अलग्रहणे तत्र लाघवम्। अतएव अलग्रहणमपि उचितं वर्तते। जातिवाद जातेः ग्रहणं न भवेत् इति कृत्वा तत्र एकग्रहणं क्रियते। फलतः अपृक्त एकाल प्रत्ययः इत्यत्र यत् स्वरूपं भगवता पाणिनिना स्थापितं तदेव स्वरूपं परम् इति भगवता भाष्यकारेण व्याख्यातम्। अग्रे सूत्रं वर्तते तत्पुरुषः समानाधिकरणः कर्मधारयः। तत्पुरुषः समानाधिकरणः कर्मधारयः एतस्य यः अर्थः सर्वैरपि तत्र ज्ञायते एव। तत्पुरुषः समानाधिकरणः कर्मधारय संज्ञकः भवति इति एतस्य व्याख्यानं वर्तते। तथैव अत्र भगवता भाष्यकारेण व्याख्यातम् अपि वर्तते। एवं तत्र काशिकाकारोऽपि प्रतिपादयति यत् सः तत्पुरुषः समानाधिकरणपदः कर्मधारय संज्ञो भवति। समानाधिकरणपदः समानाधिकरणं संकरणानि पदानि या समानाधिकरणे पदे यस्मिन् एवं भूतः तत्पुरुषः समानाधिकरणपदः इति वक्तुं शक्यते। समानाधिकरणानां समानाभिधेयः यथा परमराज्यम् उत्तमराज्यम् इति समानाधिकरणपदस्य तात्पर्यम् अत्र काशिकाकारेण विहितं वर्तते। भगवान् भाष्यकारः किं विचारयति एतस्मिन् विषये वयं तं विचारम् अत्र प्रस्तुमः। अत्र वार्तिकं भवति तत्पुरुषः समानाधिकरणः कर्मधारय चेत् समासैकार्थत्वादप्रसिद्धिः। वैयाकरणाः समासे शक्तिं स्वीकुर्वन्ति। तत्र समस्त पदघटकानि यानि पदानि तानि सूयम् अर्थं पृथक्तया न कथयन्ति, अपितु समस्तः शब्दः एव एकार्थस्य वाचकः भवति इति इयं पद्धतिः वर्तते। तत्पुरुषः समानाधिकरणयः कर्मधारय चेत् समासैकार्थत्वात् संज्ञायाः अप्रसिद्धिः। समानाधिकरणित पदस्य किं तात्पर्यम्? कैयटः एतस्य व्याख्यानं विददाति। भिन्न प्रवृत्ति निमित्त प्रयुक्तस्य अनेकस्य शब्दस्य एकस्मिन् अर्थे वृत्तिः समानाधिकरण्यम्। भिन्न प्रवृत्ति निमित्त प्रयुक्तस्य अनेकस्य शब्दस्य, अर्थात यस्मिन् वाक्ये तत्र यानि यानि पदानि सन्ति तेषां प्रवृत्ति निमित्तं भिन्नं भिन्नं भवेत्। भिन्न प्रवृत्ति निमित्त प्रयुक्तस्य अनेकस्य शब्दस्य यदा एकस्मिन् अर्थे वृत्तिः भवति तदा समानाधिकरण्यं भवति। यथा नीलोत्पलम्
नील शब्दः नीलगुणस्य वाचकः भवति। उत्पल शब्दः द्रव्यविशेषस्य वाचकः भवति। उभौ एतौ शब्दौ यदा केवलम उत्पलम द्रव्यम एव कथयतः तदा अनयोः समानाधिकरणम्। अतएव नीलम च तत्उत्पलम इत्यत्र नील शब्दः नील गुण विशिष्टम उत्पलम कथयति। उत्पल शब्दश्च केवलम उत्पलम कथयति। फलतः उभयोः एकस्मिन् अर्थे तत्र सत्वात् अत्र समानाधिकरणं भवति उभयोः इति एतद्दृष्ट्या विचारः भवति। यदा समासः समस्तशब्दः एकस्य अर्थस्य प्रतिपादकः भवति तदा नीलशब्दः नीलगुणवाचकः इति अर्थः प्रसिद्धः। उत्पलशब्दः उत्पलार्थं कथयति अयमपि अर्थः प्रसिद्धः। अपि तु समस्तशब्दः नीलोत्पलशब्दस्य एव तत्र तत् अर्थविशेषं कथयति। फलतः अत्र समानाधिकरणं कथं स्यात् इति प्रश्नः। अत्र समानाधिकरणं तत्पुरुषे अनुत्पन्नं भवति। यतो हि तत्र समासवृत्ति घटकानि यानि पदानि तेषां तत्र समानाधिकरण्यं चेत् स्यात् तर्हि तत्पुरुषत्वं न स्यात्। तत्पुरुषत्वं वर्तते तर्हि समानाधिकरण्यं न स्यात्। एवं वैपरीत्यं वर्तते। कथमत्र समानाधिकरण्यं भगवतः कथनं वर्तते। अत्र उच्यते सिद्धं तु पद समानाधिकरण्यात्। अत्र वार्तिककारः कथयति सिद्धमेव। कथं तत्पुरुष समानाधिकरण पदः तत्पुरुषः समानाधिकरण पदः कर्मधारय संज्ञो भवति इति वक्तव्यम्। समानाधिकरण पदः तत्पुरुषः समानाधिकरणे पदे यस्मिन् समानाधिकरण पदः एवं भूतः तत्पुरुषः। अत्र अर्थात तत्पुरुष समास संज्ञा विधानात् पूर्वम तत्र पदे उभेपि पदे तत्र लौकिक विग्रहवाक्ये अलौकिक विग्रहवाक्ये वा ये पदे वर्तेते ते तस्मिन् समये समानाधिकरणे भवतः। अनन्तरं तत् तत्पुरुष संज्ञा भवति। फलतः समानाधिकरण पदः सः तत्पुरुषः जायते तत्र समानाधिकरणं भवति इति कृत्वा तस्य कर्मसाधारय संज्ञा भवितुम् अर्हति इति वक्तुं शक्यते। भाष्यकारः कथयति भवतः सूत्रं वर्तते तत्पुरुषः समानाधिकरणः। अधुना सूत्रस्य रूपं स्यात् तत्पुरुषः समानाधिकरणपदः कर्मधारय। तर्हि सूत्रभेदः स्यात्। सिद्ध्यति सूत्रं तर्हि विद्यते। भाष्यकारः पुनः अपि समादधाति यथा न्यासमेवास्तु। यथा सूत्रं वर्तते तथैव वर्तते भवतु नाम तत्र समानाधिकरण पदः इति सूत्रं न भवेत्। समानाधिकरणः इत्येव तत्र स्वरूपं स्यात्। तदा उच्यते भवतः कथितं यत् तत्पुरुषः समानाधिकरणधारय इति चेत् समासैकार्थत्वात् अप्रसिद्धिः। यत् अयं दोषः भवता दत्तः वर्तते तस्य कथं तत्र निराकरणं स्यात्। भाष्यकारः कथयति नैष दोषः अयं तत्पुरुषो अस्त्येव प्राथमकल्पिकः यस्मिन् ऐकपद्यम् ऐकश्वर्यम् एक विभक्तित्वं च। अयं तत्पुरुषः प्राथमकल्पिकः कीदृशः वर्तते यस्मिन् एक ऐकपद्यम् अर्थात एक पदत्वं वर्तते। ऐकश्वर्यं समासान्त तत्र यत्र यत्र तत्पुरुष समासः तत्र समासान्तो दाता भवति। अतः ऐकश्वर्यं भवति। एक विभक्तित्वं च
प्रातिपदिक संज्ञायां जातायां तत्र स्वादिविभक्तौ सत्यां तत्र एक विभक्तित्वमपि भवति। अस्ति तादर्थात् ताच्छाप्यम्। अत्र तत्पुरुष शब्दः अत्र तादर्थात् ताच्छाप्यं वर्तते। अर्थात् तत्पुरुषार्थानि पदानि तत्पुरुष तत्पुरुष समासार्थम यानि पदानि पूर्वं विग्रह वाक्ये उपस्थापितानि भवन्ति तानि अपि तत्पुरुष शब्देन अत्र उच्यन्ते। फलतः तत्पुरुषः समानाधिकरणः कर्मधारयः इति अर्थः वक्तुं शक्यते। तत्पुरुषार्थानि पदानि तत्पुरुषः तद् यः तादर्थ्यात् ताच्छाप्यम् तस्य इदं ग्रहणम्। अर्थात तत्पुरुषः समानाधिकरणः तत्पुरुषः इत्यत्र तत्पुरुष संज्ञा विधानात् पूर्वं तत्पुरुष समास घटकानि यानि पदानि तानि यदा समानाधिकरणानि भवन्ति। एक अर्थस्य तत्र भिन्न भिन्न प्रवृत्ति निमित्तकान्यपि तत्र एकस्मिन् अर्थे तयोः पदयोः वृत्तिर्भवति चेत् एवं भूतः यः तत्पुरुषः तस्य कर्मधारयसंज्ञा भवति। इत्थं भगवता भाष्यकारेण व्याख्यातम्। अत्र अन्य सूत्रं वर्तते। अत्र एकः विचारः कश्चन आगच्छति यत् कैयटः अत्र उपस्थापयति मुख्यस्य तत्पुरुषस्य पदान्तरेण समानाधिकरणं सम्भवत्येव राजपुरुषः शोभन इति तत् कथं गौणस्य ग्रहणम्। अर्थात यत्र मुख्येन कार्यं सम्पद्यते तत्र गौणस्य ग्रहणं न भवति। यत्र मुख्यवृत्त्या कार्यं न सम्पद्यते तदा गौणवृत्त्याः ग्रहणं क्रियते। अत्र राजपुरुषः शोभनः इत्यादौ तत्पुरुषस्य पदान्तरेण समानाधिकरणं सम्भवति। तो गौणस्य ग्रहणं कथं क्रियते? एतस्य उत्तरं ददाति कैयटः नैष दोषः तत्पुरुष पदान्तरेण समानाधिकरण्यं बहिरंगम् अंतरंगं तु वर्ति पदानामेव इति तदेव आश्रयते। यद्यपि बहिरंग पदेन समानाधिकरणं भवितुम् अर्हति किन्तु तत्पुरुष वर्ति पदानां समानाधिकरणं न भवितुम् अर्हति। तदेव च इष्यते। अस्माद् हेतु अत्र गौणवृत्त्याः आश्रयणं क्रियते। तश्च सामर्थ्यात् तत्पुरुषशब्दः गौणार्थवृत्तिः परिह्रियते। तेन समासावयवानामेव पदानां कर्मधारयसंज्ञा विधीयते। समुदाये च वाक्या परिसमाप्त्या पदसमुदायस्य एकैव कर्मधारयसंज्ञा भवति न तु प्रत्येकम्। एकस्य मन समस्तस्य कर्मधारयसंज्ञा भवति। प्रश्नः भवति अत्र अयं यः प्रकरण विशेषः वर्तते सः समास विषयकः नास्ति, केवलं संज्ञा सामान्य विषयकः वर्तते। तर्हि एतस्मिन् प्रकरणे कर्मधारय समास संज्ञा विधायकस्य एतस्य सूत्रस्य अत्र उपदेशः कथं कृतो वर्तते इति प्रश्नोऽपि उदेति। कैयटः एतस्यापि समाधानं सम्यक् वर्तते। सः कथयति यत् तत्पुरुष संज्ञा प्रकरणे इयं संज्ञा अतएव न कृता वर्तते तत्र एक संज्ञाधिकारः वर्तते। अतः तत्पुरुष संज्ञैव तत्र भवितुम् अर्हति। चेत् कर्मधारय संज्ञा तत्रापि उपदिष्टा स्यात् तर्हि एकस्य एकैव संज्ञा यत् अयं यः नियमः वर्तते तस्य नियमस्य भङ्गापत्तिः स्यात् इति कृत्वा
संज्ञा विधेया संज्ञायाः प्रकरणं प्रचलत्येव इति कृत्वा बहुवता सूत्रकारेण एतस्मिन्नेव प्रकरणे समानाधिकरणः तत्पुरुषः कर्मधारय संज्ञकः भवति इति सूचनाय एतत् सूत्रमत्र दत्तं वर्तते। तो एवं भूतः विचारः अत्र कृतः वर्तते। एक संज्ञाधिकारात् तत्पुरुष संज्ञायाः बाधोमाभूत् एवं रूपेण अत्र विचारः जातः। अन्यत् सूत्रं वर्तते प्रथमा निर्दिष्टं समास उपसर्जनम्। समास शास्त्रे यत् प्रथमा दृष्टं तदुत्सर्जन संज्ञं स्यात् इति एतत् सूत्रार्थः सर्वे जानन्ति एव। अत्र कः नूतनः विचारः भगवता भाष्यकारस्य तं विचारं वयं पश्यामः। अत्र वार्तिकं भवति प्रथमा निर्दिष्टं समास उपसर्जनमिति चेत् अनिर्देशात् प्रथमायाः समासे संज्ञा प्रसिद्धिः। प्रथमा निर्दिष्टं समासोर्जनम् इति वाक्यम् इति चेत् अत्र यस्मिन् समासे प्रथमा निर्दिष्टं तस्य उपसर्जन संज्ञा भवति। किन्तु यत्र प्रथमायाः निर्देशः एव नास्ति तस्मिन् समासे कथम उपसर्जन संज्ञायाः तत्र विधानं स्यात्। फलतः तत्र उपसर्जन संज्ञा अप्रसिद्धिः स्यात्। कथं नहि कष्टादीनां समासे प्रथमां पश्यामः। यथा कष्टं श्रितः, कष्टं श्रितः इति कष्टश्रितः द्वितीया श्रितातीत गतातीत प्राप्तापन्ने इति सूत्रेण अत्र समासः भवति। अत्र समास घटकानि यानि पदानि सन्ति अत्र पदद्वयं पदानि इति न कथितं पदे वर्तते। कष्टं श्रितः, कष्टम् इति द्वितीयान्तं पदं, श्रितः इति प्रथमान्तं पदम्। अत्र प्रथमा निर्दिष्टः श्रितः इति, कष्टम् इति तु द्वितीयान्तत्वे निर्दिष्टं वर्तते। अतएव तत्र समासः द्वितीयादि सूत्रेण। फलतः अत्र कष्टम् इति पदस्य प्रथमा निर्दिष्टत्वाभावात् एतस्य उपसर्ग संज्ञैव न स्यात्, पूर्वनिपातोऽपि न स्यात्। तो श्रित कष्टः इति रूपं स्यात्, कष्टश्रितः इति रूपं न स्यात् इति अयं विचारः अत्र भवति। नहि कष्टादीनां समासे प्रथमां पश्यामः। अत्र प्रथमा व्यक्तिर्नास्ति। यतो हि सामान्य रूपेण अयं प्रश्नः कथम् उत्थितः इति पूर्वं विचारणीयम्। वस्तुतः अत्र सूत्रे प्रथमा निर्दिष्टं समास उपसर्जनम्। समासे समासिति न समास संज्ञके यत्र समासि संज्ञा यस्य भवति एवं भूतः यः संज्ञ समुदायः यः संज्ञी भवति तत्र प्रथमा निर्दिष्टं स्यात्। तस्य पदस्य प्रथमा निर्दिष्टं यत् पदं तस्य उपसर्ग संज्ञा भवेत्। तो प्रथमा निर्दिष्टं पदम् अत्र श्रितः इति भवति, न तु कष्टमिति। अतः कथम् अत्र तस्य पूर्वनिपातः भवितुमर्हति कष्टमित्यस्य इति प्रश्नः। अत्र दोषः वर्तते, तत्समाधानं कथं स्यात्। अत्र कथयति सिद्धं तु समास विधाने वचनात्। सिद्धमेतत् कथं समास विधाने प्रथमादेष्टं उपसर्जनसंज्ञं भवति इति वक्तव्यम्। समास विधाने प्रथमादेष्टं उपसर्जनसंज्ञं भवति। समास विधानम् इत्यत्र विधीयते अनेन इति विधानम्। अत्र करणे ल्युट् प्रत्ययः। समासस्य विधानम् इति समास विधानम्। अर्थात समास विधायके सूत्रे यत्र प्रथमानिर्दिष्टं भवति, अर्थात शास्त्रे। अतएव वार्तिके समास शास्त्रे प्रथमानिर्दिष्टम्। अत्र समासे नाम समास विधायके
एके सूत्रे शास्त्रे समास विधान इति उक्तम्। समास विधानेन समास विधीयते अनेनिति विधानं न तु तत्र विधान तत्र विधीयते इति विधानम् एवं तत्र भावे ल्युट् नास्ति, करणे ल्युट् वर्तते। तो समास विधाने अर्थात समास विधायक शास्त्रे यत् प्रथमादिष्टं भवति तद् उपसर्जनसंज्ञं भवति इति वक्तव्यम्। अधुना भवतुमर्हति यतो अत्र समास विधायकं शास्त्रं वर्तते द्वितीयाश्रितातीत गतात्यस्य प्राप्तापन्न इति सूत्रम्। अत्र प्रथमादिष्टं द्वितीया इति पदं वर्तते, तद्वाच्यम् अत्र कष्टं श्रियते कष्टम् इति पदं, तस्य उपसर्जनसंज्ञा भवति। पूर्वनिपाते सति कष्टश्रितः इति प्रयोगः संजायते। किन्तु प्रश्नः भवति सूत्रे समासे इति वर्तते, तो समासेन समाससंज्ञकं यत् पदं तस्यैव ग्रहणं स्यात्, न तु समास विधायक शास्त्रस्य ग्रहणं भवितुमर्हति। कथमत्र समासपदेन समास विधायक शास्त्रस्य ग्रहणं क्रियते भवता इति प्रश्नः। अत्र उच्यते, अतएव भगवान् भाष्यकारः तत्र प्रश्नम् उत्थापयति, तत्तर्हि वक्तव्यम्, अर्थात् अत्र सूत्रस्वरूपमेव तथा करणीयं स्यात्। प्रथमानिर्दिष्टं समास विधान उपसर्जनम् इति सूत्रं करणीयं नाम उच्यते, एवं नास्ति। किं न वा तादृशः ताच्छाद्यं न वा वक्तव्यं तादृश तत्र प्रथमानिर्दिष्टं समास विधाने उपसर्जनम् इति सूत्रस्वरूपं तत्र न वक्तव्यम्। यतो हि समास शब्दः समास विधायक शास्त्रं कथयति लक्षणया, अतः भाष्यकारः तादर्थात् ताच्छब्दं भविष्यति। अत्र समासार्थं शास्त्रं समासः, समासार्थं शास्त्रं नाम समास विधानाय उपदिष्टं यत् शास्त्रं, समास संज्ञा बोधनाय उपदिष्टं यत् शास्त्रं, तस्य शास्त्रस्य ग्रहणं समासीसि पदेन। कथं ग्रहणं स्यात्? लक्षणया। अतः भगवान् भाष्यकारः कथयति तादर्थात् ताच्छाब्दं भविष्यति इत्यर्थः। पुनः अत्र आक्षेपः भवति यस्य विधौ प्रथमा निर्देशः ततोऽन्यत्रोपसर्जन संज्ञा प्रसंगः। अत्र दोषः भवति यस्य विधौ प्रथमा निर्देशः क्रियते ततः अन्यत्रापि तस्य उपसर्जन संज्ञा प्राप्नोति। कथं? दोषात्र राज्ञः कुमारीं राजकुमारीं श्रितः, अर्थात एतद् वाक्यं वर्तते राज्ञः कुमारीं श्रितः। अत्र षष्ठी समासः अपि भवति, द्वितीया समासः अपि भवति। समासशास्त्रम् उभयत्र वर्तते, शास्त्रत्वं षष्ठी इति सूत्रे भी वर्तते, द्वितीया श्रितातीत गतात्यस्य प्राप्तापन्न इति सूत्रे वर्तते। फलतः अत्र राज्ञः इत्यस्यापि उपसर्जन संज्ञा स्यात्, कुमारी इत्यस्यापि उपसर्जन संज्ञा स्यात्। अस्याम् अवस्थायां कस्य पूर्वनिपातः भवेत् इति प्रश्नः। यस्य विधौ प्रथमादेशः क्रियते ततः अन्यत्रापि उपसर्जन संज्ञा प्राप्नोति। अत्र षष्ठी विधानाय उपसर्जन संज्ञा भवति, फलतः अत्र तस्य उपसर्जन अन्यत्रापि, अर्थात् तत्र कुमारी इति शब्दस्यापि तत्र द्वितीया इत्यादि सूत्रेण समास विषये तत्र उपसर्जन संज्ञा स्यात्। तर्हि किं स्यात्? श्रितादि समये उक्तं वर्तते श्रितादि समासे द्वितीयान्तं प्रथमादिष्टं तस्य षष्ठी समासे उपसर्जन संज्ञा प्राप्नोति इति दोषः। यद्यपि इत्थं वक्तुं शक्यते यतो हि तत्र एक कालावच्छेदेन समासः भवितुमर्हति। पूर्व षष्ठी समासः अनन्तरं द्वितीया समासः, तदा तु यः समासः पूर्वं भवति तस्मिन् विषये तस्मिन् तद्विधायक शास्त्रे यत् प्रथमादृष्टं राज्ञः इति तस्य उपसर्गसंज्ञा भवेत्। अनन्तरं द्वितीया समासः, तस्मिन् समासविषये तत्र कुमारी इत्यस्य
तत्र उपसर्जनसंज्ञा भविष्यति, अतः दोषः न भवति इति वक्तुं शक्यते। तथापि यतोहि तत्र पदसंस्कारपक्षः वाक्यसंस्कारपक्षः, वाक्यसंस्कारपक्षे तत्र एक कालावच्छेदेनैव तत्शास्त्रप्रवृत्तिः स्यात्, तदा तु अयं दोषः आपतेत्। तद्दोषवारणं कथं स्यात् इति प्रश्नः। तदा उच्यते सिद्धं तु यस्य विधौ तं प्रतीति वचनात्। भवतु नाम तत्र वाक्यसंस्कारपक्षे कालावच्छेदेनैव प्रवृत्तिर्भवति, किन्तु प्रवृत्ति तत्र प्रवर्तकं यः शास्त्रं वर्तते, समासविधायकं, तत्तच्छास्त्रं भिन्नं भिन्नं वर्तते। षष्ठीति शास्त्रं, द्वितीयाश्रित गतातिस् प्राप्तापन्न इति शास्त्रं। तो तत्तत् शास्त्रं प्रत्येव तत्र प्रथमादृष्टं समाससर्जनम् इत्यस्य तेन सूत्रेण तत्र एकवाक्यता भवति। पूर्वम् एकवाक्यता भवति षष्ठीति सूत्रेण, अनन्तरम् एकवाक्यता भवति द्वितीया इत्यादि सूत्रेण। तदा अत्र षष्ठ्यन्तं यत् पदं तत् समर्थ सुबन्तेन समस्यते, तत्र प्रथमादृष्टम् उत्सर्जनसंज्ञं भवति। एवमेव तत्र द्वितीयान्तं यत् पदं तत् श्रितादिपृथकैः सुबन्तैः सह समस्यते, प्रथमादृष्टम् उपसर्जनसंज्ञा भवति। एवं रूपेण तत्र भिन्न भिन्नतया एकवाक्यता भवति प्रथमादृष्टं समाससर्जनम् इति सूत्रस्य। तेन प्रथमेन तत्र प्रथमं यत् प्रवृत्तं समासविधायकं शास्त्रं तत्र अस्मिन् शास्त्रे यत् प्रथमदृष्टं तस्य उपसर्जनसंज्ञा भवति। अनन्तरं यत् द्वितीयं शास्त्रं तत्र उपदिष्टं यत् द्वितीयापदग्राह्यं यत् पदं तस्य उपसर्जनसंज्ञा भवति, अतः दोषः नास्ति। अतएव सम्यक् तत्र यतोहि भवतु नाम तत्र वाक्यसंस्कारपक्षः, किन्तु सूत्रप्रवृत्तिः तु तत्र सूत्रं तु भिन्नं भिन्नं भवति। यत् सूत्रं यत्र प्रवर्तते तत्र यत् प्रथमादृष्टं तस्य उपसर्जनसंज्ञा भवति इति रूपेण तत्र विचारः करणीयः। सिद्धं तु यस्य विधौ तं प्रतीति इति वचनात् सिद्धमेत कथं यस्य विधौ यत् प्रथमादृष्टं तद् उपसर्जनसंज्ञा भवति इति वक्तव्यम्। तो यस्य विधौ षष्ठी इति सूत्रं, प्रथमादृष्टं किं षष्ठ्यन्तं पदं षष्ठी इति, तद्ग्राह्यं पदं राज्ञा इति, तो तत्प्रथमादृष्टं तत्र राज्ञः इति पदं तस्य उत्सर्जनसंज्ञा भवति। कं प्रति कुमारीं प्रति तत् उत्सर्जनसंज्ञा भवति। एवं तत्र अनन्तरं तत्र यस्य विधौ द्वितीया तत्पुरुषविधौ प्रथमादृष्टं किं वर्तते द्वितीया इति पद बोध्यं यत् पदं कुमारीम् इति अथवा राजकुमारीम् इति तस्य उपसर्जनसंज्ञा भवति। एवं रूपेण समाधाने सति कश्चन दोषः न भवति इति वक्तव्यम्। अत्रापि भूयान् विचारः, यतोहि समयः अत्र अल्पः वर्तते इति कृत्वा तत्र विरम्यते। श्वः तत्र अष्टमी तिथि भविता इति कृत्वा परश्वः पुनः एतस्मिन् विषये वयं विचारं करिष्यामः। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।